नमस्काराः सुहृदः। ह्यः पञ्चविंशत्यधिकशततमे पाठे क्षीबु निरसने इति धातु आरभ्य हिवि दिवि धिवि जिवि प्रीणनार्थाः। एतेषु धातुषु हिवि दिवि अनयोः द्वयोर्धात्वोः रूपाणि निगदितानि। ततः अग्रे धिवि धातोः रूपम् अद्य वक्तव्यम्। प्रथमं तत् साधनीयम्। यतो हि अस्य धातोः रूपाणि हिवि दिविवत् एव न भवन्ति, अपितु सार्वधातुकेषु लकारेषु रूपभेदो भवति। स कथं भवति इति उच्यते। इदित् धातुः वर्तते, इदित्वात् नुमि धिन्व इति धातुरूपं भवति। तस्मात् धिन्व धातोः कर्तरि अर्थे लटि लकारे लटः स्थाने प्रथम पुरुषैक वचने तिबादेशे अनुबंध लोपे धिन्व ति इति रूपं भवति। तिपः सार्वधातुकत्वात् कर्तरि अर्थे विहितत्वाच्च कर्तरि शप कर्तर्थे सार्वधातुके परे धातोः शप स्यात् इत्यर्थकेन सूत्रेण शप प्रत्ययः प्राप्तः। तम शपं बाधित्वा उ प्रत्यय विधानार्थम् अत्र सूत्रम् उपन्यस्यते। तत्सूत्रमस्ति धिन्विकृण्व्यो रच। अनेन सूत्रेण कार्यद्वयं भवति। उ प्रत्ययोऽपि भवति, सहैव अकारादेशोऽपि भवति। सूत्रस्य अर्थः कः इति ज्ञानाय पूर्वं सूत्रे पदानि अन्वेषणीयानि। कानि पदानि सन्ति? धिन्विकृण्व्योः इति समस्तं षष्ठी द्विवचनान्तं पदम्। अ इति लुप्त विभक्तिकं प्रथमैकवचनं विभक्तिः अत्र लुप्ता वर्तते। अतः लुप्त प्रथमैकवचनान्तम् इदं पदम्। च इति अव्ययम्। एवं च त्रीणि पदानि सन्ति। तनादिक्रियभ्य उहु इति सूत्रात् उहु इति पदम् अनुवर्तनीयम्। च शब्दबलात् च अह अकारादेशो भवति, चात् उहु भवति। एवं च सूत्रस्य अस्य अर्थः सम्पद्यते अनयोः धिन्विकृण्व्योः नुवागम विशिष्टस्य धिन्व धातोः कृण्व धातोश्च। कृवि धातुः अग्रे उच्यमानः अस्ति। अनयोः धातोः अकारः अन्तादेशः स्यात्। अलोन्त्यस्य इति परिभाषया अन्त्यस्य स्थाने वकारस्य स्थाने अकारः आदेशो भवति। धिन्व धातोः अन्तः यः वकारः तस्य स्थाने अकारः आदेशो भवति। उ प्रत्ययश्च शपं बाधित्वा विकरणो भवति उहु। यथा तनादिभ्यः धातुभ्यः भवति, यथा डुक्रिय कर्णे इति धातोर्भवति, तथैव धिन्व धातोः कृण्व धातोश्च उहु विकरणो भवति। तत्सन्निधाने धात्वयवस्य वकारस्य लोपोपि अकारादेशोपि भवति। शब्द विषये अयम् अर्थः कुतः आगतः? सूत्रे तो नास्ति, अनुवृत्तिरपि नास्ति, तर्हि अयम् अर्थः कथं लब्धः?
अत्र अनुवृत्तिरस्ति कर्तरि शप इति सूत्रात् कर्तरि इति पदस्य, सार्वधातुके यक इति सूत्रात् सार्वधातुके इति पदस्य, द्वयोः पदयोः अनुवृत्त्या अर्थो भवति कर्तरि अर्थे विहितं यत् सार्वधातुकं तस्मिन् परे, कर्तर्थे सार्वधातुके परे। अयमेव अर्थः उक्तः अस्ति कर्तरि शप इत्यत्र। कर्तरि शप इत्यत्र यह अर्थः उक्तः कर्तर्थे सार्वधातुके परे, स एव अर्थः अत्रापि आगतः कर्तरि इति सार्वधातुके इति द्वयोः पदयोः अनुवृत्त्या। कर्तर्थे सार्वधातुके प्रत्यये परे किं भवति? शप विकरणो भवति। अतः तस्मिन्नेव विषये शप प्रत्यय प्राप्ति विषये शपं बाधित्वा अनेन उः विकरणो भवति। एवं च शप विषये इत्यर्थः कथं लब्धः इति ज्ञातम्। कर्तरि इति पदस्य सार्वधातुके इति पदस्य च अनुवृत्त्या भवतु। तर्हि इदानीं धिन्व ति इति रूपम् अस्ति, तत्र शप प्रत्ययः प्राप्तः, तं बाधित्वा धिन् विकृण्व्यो रच इति सूत्रेण उः विकरणः क्रियते। तस्मिन् परे अकारस्य लूप वकारस्य स्थाने अकारादेशोऽपि भवति। कार्यद्वयं जातम्, उः विकरणः जातः, वकारस्य स्थाने अकारादेशोऽपि जातः। तर्हि किं रूपं जातं? धीन उ ति जातम् इदं रूपम्। अत्र उ प्रत्यये परे अकारस्य लोपः क्रियताम्। अतो लोपः इति सूत्रेण, अतो लोपः इति सूत्रस्य अर्थः कः अस्ति? आर्धधातुकोपदेश काले यत् अकारान्तं तस्य अकारस्य लोपो भवति आर्धधातुके प्रत्यये परे। तो आर्धधातुक प्रत्ययः कः अस्ति? उः। उ प्रत्ययः आर्धधातुकः अस्ति। शबादयः ये विकरणाः सन्ति ते षित्वात् सार्वधातुक संज्ञकाः सन्ति, तिङ् सार्वधातुकम् इत्यनेन। अयं तु षित् नास्ति, अतः षित्वा भावात् सार्वधातुकं न भवति, अपितु आर्धधातुकं शेषः इति सूत्रेण आर्धधातुक संज्ञको भवति। तस्योपदेश काले अकारान्तम् अस्ति धिन इति, आर्धधातुकोपदेशे यत् अकारान्तम्, आर्धधातुकः कः? उः। तस्य उपदेश काले विधान काले अकारान्तं किं? धिन इति। यतो हि प्रथमं वकारस्य स्थाने अकारादेशः क्रियते, तदनन्तरम् उः विकरणं भवति। अतः आर्धधातुकोपदेश काले अकारान्तं यत् वर्तते धिन इति, तस्य अन्त्यस्य अकारस्य लोपो भवति आर्धधातुके प्रत्यये परतः, उ प्रत्यये परतः। एवञ्च अकारस्य लोपे कृते किं रूपं जातं? धिन् उ ति। इदानीं धिन् इति लघुपदं भवति, अन्त्यवर्णः नकारः, तत्पूर्ववर्ती वर्णः इकारः, सः लघुः वर्तते। अतः धिन् इति रूपं लघुपदम् अस्ति, अंगम अपि अस्ति उ प्रत्यये परतः। अतः लघुपदस्य धिन् इति अंगस्य इकारस्य उपधाभूतस्य तुगंत लघुपदस्य च इति सूत्रेण उ इति आर्धधातुके प्रत्यये परतः गुणः प्राप्तः। प्राप्तो भवति न? धिन् उ ति, उ इति आर्धधातुकम् अस्ति, तस्मिन् परे लघुपदम् अंगम् अस्ति धिन् इति, तस्य उपधाभूतः इक् वर्तते इकारः, तस्य इकारस्य स्थाने गुणः प्राप्तः। किन्तु
गुणो न भवति। कुतो न भवति? तत्र हेतुरुक्तः अतो लोपः तस्य स्थानिवद् भावात् लघुपद गुणो न। अतो लोपः इति सूत्रेण यह अकार लोपः कृतः तस्य लोपस्य लोप रूपाजादेशस्य अचः परस्मिन् पूर्व विधौ इति सूत्रेण स्थानिवद् भावो भवति। स्थानिवद् भावे कृते सति स्थानिनि अकारे सति यन्न भवितुम् अर्हति। अकारे सति किं न भवितुम् अर्हति? गुणः। यतो हि अकारे सति धिन इति लघुपदं न भवति, तस्य उपधाभूतः इक् न भवति। अतः अकारे सति गुणो भवितुं नार्हति। स्थानिनि सति यन्न भवति तत् आदेशेपि न भवति स्थानिवद् भावेन। यतो हि अचः परस्मिन् इत्यनेन उभयाति देशो भवति, भावाति देशोपि भवति अभावाति देशोपि भवति। स्थानिनि सति यद् भवति तद् भवतु इति भावाति देशः। स्थानिनि सति यन्न भवति तन्न भवतु इति अभावाति देशः। कामम् अतिदिश्यताम् सच्चा सच्चापि नेह भारोस्ति। भगवता भाष्यकृता उक्तम् अस्ति सत् भावः असत् अभावः उभयम् अपि अतिदेष्टव्यम् इति भाष्यकृता निगदितम् अस्ति। अतः अभावातिदेशेन अत्र स्थानिनि अकारे विद्यमाने सति यन्न भवति गुणः स गुणः अकार लोपे कृतेपि न भवति स्थानिवद् भावेन। अतः पुगन्त लघुपथ गुणा भावे तिपि प्रत्यये परतः उकारस्य गुणो भवति। तिप् प्रत्ययः सार्वधातुक संज्ञकः अस्ति। तस्मिन् परे धेनु इति अंगमस्ति। तस्य अंगस्य इकः उकारस्य अन्त्यस्य उकारस्य गुणो भवति ओकारः। तिपि सिपि मिपि च परतः गुणो भवति। अन्येषु प्रत्ययेषु परतः गुणो भवितुं नार्हति। यतो हि तशादयः अन्ये प्रत्ययाः अपितः सन्ति। अपित्वात् सार्वधातुकम् अपित् इति सूत्रेण ङिद्वद् भावो भवति। अतः ङिति परे किङिति च इति गुणनिषेधो भवति। तसि झौ थसि थे वसि मसि च परतः गुणो न भवति उकारस्य। तिपि सिपि मिपि परतः गुणो भवति। अतः तिपि रूपं जायते उकारस्य गुणे उकारे कृते धिनोति। सिपि धिनोषि सकारस्य षत्वम् आदेश प्रत्ययो इति मूर्धन्यादेशः इन् भवति। ओकारः तस्मात् परः यः प्रत्ययः सिः तस्य अवयवः यः सकारः तस्य षत्वं भवति। मिपि धिनोमि। धिनोमि इत्यत्र यद् वक्तव्यं तत् अग्रे सद्यः एव उच्यते। तसः ङित्वात् गुणाभावे धेनुतः इति रूपम्। बहुवचने झौ झकारस्य अन्तादेशे धेनु अन्ति उकारस्य यणि गुणस्तु न भवति ङित्वात्। अतः यणि कृते धिन्वन्ति इति रूपम्। मध्यम पुरुष द्विवचने थसि धेनुथः, बहुवचने धेनुथः। इदानीम् उत्तम पुरुष द्विवचने बहुवचने च रूपं वक्तव्यम्। किं रूपं भवति? धेनु वस् धेनु मस्। अस्याम् अवस्थायां विशेषो वक्तव्यः। सः विशेषः कः? तत्र पुनः उकारलोपार्थम् उप्रत्यय रूपः यः उकारः तल्लोपार्थं सूत्रम् उपन्यस्यते।
सूत्रमस्ति लोपश्चास्यान्यतरस्यां मोहो। अत्र पदानि सन्ति लोपः च अस्य अन्यतरस्यां मोहो इति। मोह इत्यत्र समासः। म च व च मौ तयोः मोह सप्तमी द्विवचनान्तम् इदं पदम्। लोपः इति प्रथमैकवचनान्तं, च इति अव्ययम्, अस्य इति षष्ठ्यैकवचनान्तम्, अन्यतरस्याम् इति अव्ययम्। तर्हि सूत्रस्य अर्थः कः जायते? अर्थः उच्यते असंयोग पूर्वो यः प्रत्ययोकारः तदन्तस्य अंगस्य। अयम् अर्थः कुतः आगतः? सूत्रे तु एतेषु किमपि पदं नास्ति, तर्हि अनुवृत्तिः अन्वेष्टव्या। अस्मात् सूत्रात् पूर्वम् अस्ति अग्रिमं सूत्रम्। अग्रिमं सूत्रं किमस्ति? उतश्च प्रत्ययाद् संयोग पूर्वात्। तत्र यः निर्दिष्टः उकारः, स उकारः अत्र अस्य इति पदेन परामृश्यते। लोपश्च अस्य, अस्य कस्य? उकारस्य। कीदृशस्य उकारस्य? तदर्थं संपूर्णं सूत्रम् अनुवर्तनीयम्। उतश्च प्रत्ययात् असंयोग पूर्वात्। असंयोग पूर्वात् इत्यपि उकारस्य विशेषणम्, प्रत्ययात् इत्यपि उकारस्य विशेषणम्। तत्र प्रत्यय शब्दः प्रत्यय संबंधिनी अर्थे वर्तते। प्रत्यय अर्थात प्रत्यय संबंधी। अभेदेन अन्वयो नास्ति। प्रत्यय संबंधिनी इत्यस्य अभेदेन अन्वयः, प्रत्ययस्य अभेदेन अन्वयः नास्ति। प्रत्यय रूपः यः उकारः एतादृशः अर्थो नास्ति, अपितु प्रत्यय संबंधी यः उकारः। तेन अग्रिमेण सूत्रेण तु हेर्लुक् विधीयते, अनेन सूत्रेण उकारस्य लोपो विधीयते। कः अर्थः जातः? असंयोग पूर्वः। संयोगः पूर्वो न भवति यस्मात् स असंयोग पूर्वः। यस्मात् कस्मात्? उकारात्। यस्मात् उकारात् पूर्वः संयोगो न भवति, तादृशः यः उकारः। पुनः कीदृशः उकारः? प्रत्ययः अर्थात प्रत्यय संबंधी। प्रत्यय संबंधी यः उकारः। विशेषणद्वयम् उकारस्य। अतएव उक्तम् असंयोग पूर्वो। असंयोग पूर्वो यः प्रत्ययोकारः। प्रत्ययोकारः अर्थात प्रत्यय संबंधी उकारः। तदन्तस्य अंगस्य। अयम् उकारः विशेषणम् अस्ति। कस्य? अधिकृतस्य अंगस्य। अंगस्य इति अधिकारो वर्तते। अंगस्य इति विशेष्यम्, तस्य विशेषणम् अस्ति उकारः। विशेषणे तदन्त विधिर्भवति, अतः अर्थो जायते उकारान्तस्य अंगस्य। अर्थो जातः असंयोग पूर्वः यः प्रत्यय संबंधी उकारः, तदन्तं यत् अंगम तस्य अंगस्य किं भवति? लोपो वा भवति। अन्यतरस्याम् इति पदम् अर्थं वर्तते, तस्य अर्थः विकल्पः, अतः अर्थो जायते लोपो वा स्यात्। विकल्पेन लोपो भवति, भवति न च भवति। पक्षभेदेन एकस्मिन् पक्षे उकार लोपो भवति, अपरस्मिन् पक्षे न भवति। तेन रूपद्वयं सिद्ध्यति। कुत्र भवति अयं लोपः? मोह परयोः। मकारे परे, वकारे च परे। वसि वकारः वर्तते, मसि मकारः वर्तते, अतः वसि मसि च परे इदं सूत्रं
प्रवर्तते। धेनुवस् धेनुमस् इति रूपमस्ति। सूत्रार्थं घटयतु। असंयोग पूर्वः यः प्रत्यय संबंधी उकारः। धेनु इत्यत्र प्रत्ययः एव वर्तते उकारः। स उकारः प्रत्यय संबंधी अपि भवति, प्रत्ययावयवोऽपि भवति व्यपदेशिवद् भावेन। यथा अकारः एव अकारान्तं भवति, अकारः एव अकारादिः भवति, अजादिः भवति व्यपदेशिवद् भावेन। तथैव अत्रापि उकारः यः प्रत्ययः स प्रत्ययावयवोऽपि भवति, प्रत्यय संबंधी अपि भवति। असंयोग पूर्वः यः प्रत्ययोकारः कः? उहु। तदन्तं यत् अंगम तत् किं? धीनु। तस्य अंगस्य लुपो भवति। अलोन्त्यस्य इत्यनेन अन्त्यस्य उकारस्य भवति। तस्य अंगस्य अन्त्यः यः उकारः तस्य विकल्पेन लुपो भवति। वकारे मकारे च परे। वसि इत्यत्र वकारः परः, मसि इत्यत्र मकारः परः। तयोः परयोः उकारस्य विकल्पेन लोपो जायते। वकार लोपे कृते रूपं भवति धिन्वः धिन्मः। उकार लोपाभावे धिनुवः धिनुमः। सिद्धं रूपम्। उत्तम पुरुषैक वचने निपि अपि मकारः वर्तते। मिपि मकारः यथा मसि मकारः तथा मिपि मकारः। तस्मिन् मकारे परे धिनु शब्दस्य उकारस्य लोपो भवति न भवति। किं रूपं साधितं? धिनोमि। कुतो न भवति? तत्रापि लोपः प्राप्तः। लोपश्चास्यान्यतरस्याम् इति सूत्रेण मिपि परे अपि लोपः प्राप्तः। किन्तु सहैव धेनुमि इत्यत्र मिपि परे उकारस्य गुणः अपि प्राप्तः। सार्वधातुकार्धधातुकयोः गुणः अपि प्राप्तः। उभयोः प्राप्त्योः किं विधेयं? विप्रतिषेधे परं कार्यं। परं कार्यं किं? परं कार्यम् अस्ति गुणः। स साप्तमिकः। अयं षष्ठः लोपश्चास्यान्यतरस्यां मोह इति षष्ठाध्याये वर्तते। चतुर्थे पादे सः गुणः वर्तते सप्तमाध्याये सार्वधातुकार्धधातुकयोः इति। अतः परत्वात् किं भवति? उकार लोपं बाधित्वा गुणो भवति। गुणे कृते लोपस्य प्रसंगो नास्ति। अतः मिपि रूपं जायते धिनोमि। वसि मसि तु गुणस्य प्रसंग एव नास्ति। किंच च इति निषेधात्। अतः तत्र उकार लोपो भवति। एवं च लटि लकारे रूपाणि सर्वाणि साधितानि। मिपि कथम न भवति गुणः इति लिखितं वर्तते। मिपि तु परत्वात् गुणः लोपं बाधित्वा गुणो भवति धिनोमि। एवं च लटि लकारे रूपाणि कीदृशानि भवन्ति? धिनोति धेनुतः धिन्वन्ति। धिनोषि धेनुथः धेनुथ। धिनोमि धिन्वः धिनुवः धिन्मः धिनुमः। आर्धातुक लकारिषु तु कोऽपि विशेषो नास्ति। लिटि धिन्व धातोः दिधिन्व दिधिन्वतुः दिधिन्नुः इत्यादीनि यथा अन्येषां पूर्वोक्तानां धातूनां रूपाणि उक्तानि तथैव। लुटि धिन्विता लिटि धिन्विष्यति। लोटि पुनः सार्वधातुके लकारे एतानि कार्याणि भवन्ति। कानि? वकारस्य अकारादेशः धिन्विकृण्व्यो रच इति सूत्रेण वकारस्य स्थाने अकारादेशः शपं बाधित्वा उहु विकर्णः। तस्मिन् परे अकारस्य अतु लोपः इति लोपः। किंच वकारे मकारे च परे तत्र वसः
मसः सकार लोपे कृते नित्यंगितः इत्यनेन वे में परतः वकारे मकारे च परे लोपश्चास्यान्यतरस्याम्बुः इति विकल्पेन उकार लोपो भवति। तत्र मध्यम पुरुषैक वचने हेह लोपार्थम अपि एकं सूत्रम अस्ति। धिनोतु धिनुतात धिनुताम धिन्वन्तु धेनु धेनुतात। अत्र आशिषि पक्षे तु तो ह्यो तातंग इति तातंग आदेशे कृते धिनुतात इति रूपम विद्यादौ धेनु इति रूपम। तत्र हि क्व गतः सेह स्थाने सेर हि पिच्च इति हिरादेशो भवति। तस्य हेः लोपार्थं सूत्रमस्ति किम उतश्च प्रत्ययाद् असंयोग पूर्वात्। अस्य अर्थस्तु पूर्वं विवृतः एव। असंयोग पूर्वो यः प्रत्ययो कारः तदन्तात् अंगात् परस्य। अत्र अंगस्य इति अनुवृत्तं पंचम्यन्ततया विपरिणम्यते। असंयोगात् असंयोग पूर्वात् इति पंचम्यन्ततया अंगस्य इति पदं पंचम्यन्ततया विपरिणम्यते। अतः अर्थो भवति तदन्तं यत् अंगम तस्मात् परस्य हेर लुक भवति लुक स्यात्। धेनु हि सेह स्थाने हि आदेशो जातः। धेनु हि इत्यत्र इदं सूत्रं प्रवर्तते। असंयोग पूर्वः यः प्रत्यय संबंधी उकारः धेनु इत्यत्र अन्त्यः उकारः तस्मात् तदन्तात् अंगात् धेनु शब्दात् परः यः हि तस्य हेः अनेन सूत्रेण लुक् भवति। लुकि कृते धेनु इति रूपं सिद्धं भवति। आशिषि तातंग आदेशे धेनुतात् इति रूपम्। अन्यानि रूपाणि तथैव धेनुतं धेनुता उत्तम पुरुषे आडागमो भवति। धेनु मी इत्यस्याम् अवस्थायां मकारे परे उकारस्य लोपः प्राप्तः। तं लोपं बाधित्वा किं भवति मेर्निः इत्यनेन नित्यत्वात् मेः स्थाने निः आदेशो भवति। किंच आडुत्तमस्य पिच्च इत्यनेन आडागमोऽपि भवति। धेनु आ नी उकारस्य गुणे अवादेशे धिनवानी। तथैव द्विवचने बहुवचने वसि मसि च सकारस्य नित्यंगितः इति लोपे उकार लोपं बाधित्वा नित्यत्वात् आडुत्तमस्य पिच्च इति आडागमे आटः पित्वात् अत्र किङिति च इति निषेधो न प्रवर्तते। अतः उकारस्य गुणो भवति अवादेशो भवति। अतः धीनवाव धीनवाम इति रूपाणि भवन्ति। अतः लोटि रूपाणि सन्ति धेनोतु धेनुतात् धेनुतां धिन्वन्तु धेनु धेनुतात् धेनुतं धेनुता धीनवानि धीनवाव धीनवामा। अत्रैव पाठः विरम्यते। ओम शांति शांति शांति।